ॐ श्री गणेशाय नमः। ॐ श्री गुरुवे नमः। ॐ नमः शिवाय। श्री महागणपति सहस्रनाम स्तोत्रम्। श्री गणपतिरुवाच ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो अघनाशनः कुमारगुरुर्ईशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः सम्मितो अमितः कुष्माण्डसाम सम्भूतिर्दुर्जयो धुर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मवित् प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तः अस्थः सूर्यमण्डल मध्यगः कराहति ध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्य हत दैत्यश्रीः पादाहति जितक्षितिः सद्यो जातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत् प्रसहनो गुणिनाद प्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाख संस्थितः चित्रांगः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारक अस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः अस्मरः प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः
वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभुः शम्भुतेजाः शिवाशोकहारी गौरीसुखावहः उमाङ्गमलजो गौरीतेजो भूः स्वरधुनीभवः यज्ञकायो महानादो गिरिवर्षमाशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्मूर्धा ककुप्श्रुतिः ब्रह्माण्डकुम्भश्चिद्व्योमभालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमेषो अग्नय अर्क सोमदृक् गिरीन्द्रैकरदो धर्माधर्मोष्ठः सामवृंहितः ग्रहरक्षदशनो वाणिजिह्वो वासवनासिकः भ्रूमध्य संस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलांसः सोमार्कघण्टो रुद्र शिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः व्योमनाभिः श्रीहृदयो मेरुपृष्ठो अर्णवोदरः कुक्षीयस्थः यक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलोरुर्दस्त्रजानुकः पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केलीसरोवरः सद्भक्तध्याननिगडः पूजावारिनिवारितः प्रतापी काश्यपो मन्ता गणकोविष्टपी बली यशस्वी धार्मिको जेता प्रथमः प्रमथेश्वरः चिन्तामणिर्द्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोधृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठ श्रीर्भोगदो भूषितासनः नन्दानन्दितपीठ श्रीर्भोगदो भूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्या नित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्तय अम्बुजालयः लिपिपद्मासनाधारो वह्निधाम त्रयालयः उन्नतप्रपदो गूढगुल्फः संवृतपार्शनिकः पीनजङ्घः श्लिष्टजानुः स्थूलोरुह प्रोन्नमत्कटिः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीन अस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः
भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुः हरस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः अस्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटिसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटिर्कटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरच्छदः रक्तो रक्ताम्बरधरो रक्तमालाविभूषणः रक्ते क्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतः श्वेताम्बरधरः श्वेतमालाविभूषणः श्वेत आत्पत्ररुचिरः श्वेतचामरविजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढयः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदेववरः शारङ्गी बीजपूरी गदाधरः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः इक्षुचापधरः शूलीचक्रपाणिः सरोजभृत् पाशीधृतोत्पलः शालीमञ्जरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्रिकम्बूधरो विधृताङ्कुशमूलकः करस्थ आम्रफलश्च्युतकलिकाभृत् कुठारवान् पुष्करस्थ स्वर्णघटीपूर्णरत्नाभिवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः दक्षिण उमामहेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः आमोदमोदजननः सम्प्रमोदप्रमोदनः संवर्धितमहावृद्धिर्रिद्धिसिद्धिप्रवर्धनः दन्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः विघ्नसम्प्लवः पद्मः सर्वोन्नतमदद्रवः विघ्नकृन्निम्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्नयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः कामिनी कान्तवक्त्र श्रीरधिष्ठितवसुन्धरः कामिनी कान्तवक्त्र
सर्वत्र श्रीरधिष्ठितवसुन्धरः वसुधारामदोन्नादो महाशङ्खनिधिप्रियः नमद्वसुमतीमाली महापद्मनिधिः प्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक् ऐरावतादि सर्वाशा वारणो वारणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिकरो विजया विजयावह अजयार्चितपादाब्जो नित्यानन्दवन स्थितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्ता अनन्तसुखदः सुमङ्गल सुमङ्गलः ज्ञानाश्रयः क्रियाधार इच्छाशक्तिनिषेवितः सुभगा संश्रितपदो ललिता ललिताश्रयः कामिनी पालनः कामकामिनी केलीलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वाम रामो ज्येष्ठा मनोरमः रौद्रीमुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजनन्त्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्छिष्टोच्छिष्टगणको उच्छिष्टगणको गणेशो गणनायकः सार्वकालिक संसिद्धिर्नित्यसेव्यो दिगम्बरः अनपायो अनन्तदृष्टिरप्रमेयो अजरामरः अनाविलो अप्रतिहतिरच्युतो अमृतम् अक्षरः अप्रतर्क्यो अक्षयो अज्ययो अनाधारो अनामयो अमलः अमेय सिद्धिरद्वैतम् अघोरो अग्निसमाननः अनाकारो अब्धिभूम्य अग्निबलघ्नो अव्यक्तलक्षणः आधारपीठम् आधार आधेयवर्जितः आखुकेतन आशापूरक आखु महारथः इक्षुसागर मध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेक श्रीरिक्षुचापनिषेवितः इन्द्रगोपसमान श्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलमण्डितः इद्मप्रिय इडाभाग इडावान् इन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशान प्रिय इतिहा
ईशनात्रयकल्पान्त इहामात्र विवर्जितः उपेन्द्र उडुभृन्मौलिर् उडुनाथ करप्रियः उन्नतानन उत्तुंग उदारस्त्रिदशाग्रणिः ऊर्जस्वान् उष्मलमद उहापोह दुरासदः ऋग्यजुः साम नयन रिद्धि सिद्धि समर्पकः ऋजुचित्तैकसुलभोरिणत्रय विमोचनः लुप्तविघ्नः स्वभक्तानां लुप्तशक्तिः सुरद्विषां लुप्तश्रीर्विमुखार्चानां लूताविस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः ऐजिताखिलदैत्यश्रीरैधिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यम् ऐहिक आमुष्मिकप्रदः ऐरम्मदसमोन्मेष ऐरावत समाननः ओंकारवाच्य ओंकार ओजस्वान् ओषधीपतिः औदार्यनिधिर् औधत्य धैर्य औन्नत्य निःसमः अंकुशः सुरनागानाम् अंकुशाकार संस्थितः अह समस्त विसर्गान्तपदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दिकलभाननः कर्म साक्षी कर्म कर्ता कर्मा कर्म फलप्रदः कदम्ब गोलकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गः खान्तान्तः अस्थः खनिर्मलः खान्त अन्तः अस्थः खनिर्मलः खल्वाट शृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढयो गहनो गद्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाण पूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुडाब्धि अस्थो गुरुगम्यो गुरुर्गुरुः घंटा घर घरिका माली घट कुंभो घटोदरः अंकारवाच्यो अंकारो अंकाराकार शुंडभृत् चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचर पिता चिन्तामणिश्चरवनलालसः छन्दश्छन्दोद्भवश्छन्दो दुर्लक्षयश्छन्दविग्रहः जगद्योनिर्जगत् साक्षी जगदीशो जगन्मयः जप्यो जप परो जाप्यो जिह्वा सिंहासन प्रभुः स्रवद्गण्डोल्लसद्धान झङ्कारी भ्रमराकुलः टङ्कार अस्फार सम्रावष्टङ्कार मणिनुपुरः
पल्लवान्त अस्थ सर्वमन्त्रेषु सिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढोङ्को ढुण्ढिविनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः अस्थाणुः अस्थाणुप्रियः अस्थाता अस्থাवरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानं दमो दया दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्वीपघटो देवार्थनृगजाकृतिः धनं धनपतेर्बन्धुर्धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः ध्वनिप्रकृतिचित्कारो ब्रह्माण्डावलीमेखलः नन्दयो नन्दीप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात् परः पशुपतिः पशुपाशविमोचनः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्नवदनः प्रणताज्ञाननाशनः प्रमाणप्रत्यातीतः प्रणतार्तिनिवारणः फणिहस्तः फणिपतिः फूत्कारः फणितप्रियः फणिहस्तः फणिपतिः फूत्कारः फणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्रयचीत्कारो ब्रह्माण्डावलीमेखलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोमयः मेखलाहीश्वरो मन्दगतिर्मन्दनिभेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्षयो लय अस्थो लड्डुकप्रियः
लासप्रियो लास्य परो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रीवज्रनिवारणः विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः शब्दब्रह्मशमप्राप्यः शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शम्बरेश्वरः षड्ऋतुकुसुमस्रग्विषडाधारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषज भेषजम् सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः सिन्दूरितमहाकुम्भः सदा सद्भक्तिदायकः साक्षी समुद्रमथनः स्वयं वेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्ति पिशाचीशो हवनं हव्यकव्यभुक् हव्यं हुतप्रियो हृष्टो हृल्लेखामन्त्रमध्यगः क्षेत्राधिपः क्षमा भर्ता क्षमा क्षमपरायणः क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणिसुरद्रुमः धर्मप्रदो अर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः आभिरूप्य करो वीर श्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भोरुष्टचित्तप्रसादनः पराभिचारशमनो दुःखहा बन्धमोक्षदः लवस्त्रुटिः कलाकाष्ठानिमेषस्तत्परक्षणः घटिमुहूर्तः प्रहरो दिवानक्तम् अहर्निशम् पक्षो मासर्त्वयनाब्दयुगं कल्पो महालयः राशिस्तारातिथिर्योगो वारः कर्णम् अंशकं लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशिरविः कालः सृष्टिः स्थितिर्विश्वम् अस्थावरं जङ्गमं जगत् भूरापो अग्निर्मरुद्व्योम अहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः सिद्धविद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरितः शैलाभूतं भव्यं भवोद्भवः
सांख्यं पातञ्जलं योगं पुराणानि श्रुतिः स्मृतिः वेदांगानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम् वैखानसं भागवतं मानुषं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनम् आर्हतसंहिता सदसद्व्यक्तम् अव्यक्तं सचेतनम् अचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यम् अनुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा श्रौ षड्वषड्वशं नमः श्रौ षड्वषड्वशं नमः ज्ञानं विज्ञानमानन्दो बोधः संवित्समो समः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीर एकवीर एको अनेक स्वरूपधृक् द्विरूपो द्विभुजो द्वयक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्तमः पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवमात्रिकः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्षप्रियः पञ्चबाणः पञ्चशिखात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदूरः षट्कर्मा षड्गुणः षड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः सप्तच्छन्दोनिधि सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः
अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभृद् अष्टपत्राम्बुजासनः अष्टशक्तिसमान श्रीर् अष्टैश्वर्यप्रवर्धनः अष्टपीठोपपीठ श्रीर् अष्टमातृसमावृतः अष्टभैरवसेव्यो अष्टवसुवन्दयो अष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविः प्रियः अष्टश्रीर् अष्टसाम श्रीर् अष्ट ऐश्वर्यप्रदायकः नवनागासनाध्यासी नवनिध्य अनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथ महानाथो नवनागविभूषितः नवनारायणस्तुल्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापी विग्रहः एकादश महारुद्रैः स्तुतश्च एकादशाक्षरः द्वादश द्विदशाष्टादिदोर्दण्डास्त्रनिकेतनः त्रयोदशभिदा भिन्नो विश्वे देवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दश मनुप्रभुः चतुर्दशाद्य विद्याढयश्चतुर्दश जगत्पतिः साम पञ्चदशः पञ्चदशी शीतांशुनिर्मलः तिथि पञ्चदशाकारस्तिथ्या पञ्चदशार्चितः षोडशाधारनिलयः षोडश स्वरमात्रिकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कलासप्तदशी सप्तदश सप्तदशाक्षरः अष्टादश द्वीपपतिरष्टादश पुराणकृत् अष्टादश औषधिसृष्टिरष्टादश विधिः स्मृतः अष्टादश लिपिव्यष्टिसमष्टिज्ञानकोविदः अष्टादशान्नसम्पत्तिर् अष्टादश विजातिकृत् एकविंशः पुमान् एकविंशत्य अङ्गुलीपल्लवः चतुर्विंशति तत्त्वात्मा पञ्चविंशाख्यपुरुषः सप्तविंशति तारेशः सप्तविंशति योगकृत् द्वात्रिंशद् भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत् तत्त्वसम्भूतिरष्टत्रिंशत् कलात्मकः पञ्चाशद् विष्णुशक्तिशः पञ्चाशन्मातृकालयः द्विपञ्चाशद् वपुः श्रेणी त्रिषष्ट्य अक्षरसंश्रयः पञ्चाशद् अक्षरश्रेणी पञ्चाशद् रुद्रविग्रहः
चतुःषष्टिमहासिद्धियोगिनी वृन्दवन्दितः नमद् एकोनपञ्चाशन्मरुद्वर्गनिरर्गलः चतुःषष्टय अर्थनिर्णेता चतुःषष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा शननवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायतेक्षणः शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापः दशसाहस्रफणिभृत्फणिराजकृतासनः अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठितः लक्षाधारः प्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षानां जीवानां देहसंस्थितः कोटिसूर्यप्रतिकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्य अष्टकोटिवैनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः मन्त्रित अवयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः अनन्तदेवतासेव्यो हय अनन्तशुभदायकः अनन्तनाम अनन्तश्रीरनन्तो अनन्तसौख्यदः अनन्तशक्तिसहितो हय अनन्तमुनिसंस्तुतः ॐ श्रीगणगणपतये नमः। ॐ श्रीगणगणपतये नमः। ॐ श्रीगणगणपतये नमः।